क्रियाभिन्नं सर्वं सिद्धम्। अनन्तरं तर्हि एतावत्पर्यन्तं जातं प्रातःकाले किं तत्सिद्धं सन्निपत्योपकारकस्य आरादुपकारकात् बलीयस्त्वम्। नाम आरादुपकारकस्य अपेक्षया सन्निपत्योपकारकं प्रबलम् खलु। सन्निपत्योपकारकं प्रबलम् अनन्तरम् आरादुपकारकं दुर्बलम्। सत्यं वा न? किमर्थम् इति युक्तिः प्रदर्शिता। अनन्तरम् अतः एव स्थाणौ स्थाण्वाहुतिं जुहोति इति विहिता स्थाण्वाहुतिः यूपवृष्टन स्थाणुद्वारा यूपसंस्कारार्थः। अत एव नाम तस्मात् कारणात्, इसलिए तस्मात् कारणात् नाम कस्मात् कारणात् सत्यं सम्यक् आरादुपकारकस्य अपेक्षया यस्मात् कारणात् सन्निपत्योपकारकस्य प्राबल्यं तस्मात् कारणात् स्थाणु स्थाण्वाहुतिं जुहोति। स्थाणुः नाम स्थाणुर्वा पुरुषो वा इति श्रुतं खलु। स्थाणुः नाम खलु वृक्षस्य कर्तनानन्तरम् अधोभागः यः भवति नाम भूमौ किञ्चित् दृश्यते एतावत्पर्यन्तं खलु, एतावत्पर्यन्तं दृश्यते, सः भागः स्थाणुः इति उच्यते। स्थाणुः वा स्थाणु स्थाण्वाहुतिं जुहोति। स्थाणुं कृते किं कर्तव्यं? स्थाण्वाहुतिः देया इति विहिता स्थाण्वाहुतिः यूपवृश्चन स्थाणुद्वारा यूपसंस्कारार्थः। यूपस्य निर्माणं कथं भवति? प्लास्टिक् द्वारा भवति वा? तर्हि कथं भवति? हा, वृक्षस्य कर्तनं क्रियते। कर्तनं कृत्वा यः वृक्षस्य अग्रिमभागो भवति सः यूपः खलु। अधोभागः यः अवशिष्टो भवति सः स्थाणुः। तादृश अवशिष्टभागं प्रति स्थाणुं प्रति आहुतिः दीयते। आहुतिः दीयते चेत् किं भवति इत्युक्ते स्थाणौ स्थाण्वाहुतिं जुहोति इति विहिता स्थाण्वाहुतिः यूपवृश्चन स्थाणुद्वारा यूपवृश्चनं वृश्चनं नाम छेदनं यूपस्य छेदनं क्रियते। छेदनानन्तरं यः स्थाणुः अवशिष्टो अस्ति तं प्रति यदा आहुतिः दीयते तादृशस्थाणुद्वारा स्थाणुमुखेन यूपसंस्कारार्थः यूपं प्रति संस्कारं करोति। यद्यपि स्थाणुम् उद्दिश्य होमः क्रियते खलु, परन्तु संस्कारः कुत्र भवति? यूपे भवति। एतत् कथमस्ति? लोके आभाणकमस्ति किं कन्नडभाषायां बफेलो జ్వరమొస్తే ఈ బుల్‌కి ఇది ఏసారని ఉంది ఒకటి వెయిట్‌గా ఇంకొక దానికి మెడిసిన్ ఇచ్చేది వేరే దానికి జ్వరమొస్తే వేరే దానికి మెడిసిన్ ఇస్తారు అని. హ్మ్. ఏముంది? एवम् एकत्र एकं चलति अन्यत्र अन्यत् भवति खलु। अत्रापि स्थाणुं प्रति आहुतिः दीयते खलु, परन्तु संस्कारः कुत्र भवति? स्थाणौ न भवति, यूपे भवति। किमर्थम् इत्युक्ते यूपः कस्मात् आगतः खलु। अतः स्थाणुं प्रति संस्कारः क्रियते चेदपि यूपं प्रति संस्कारो गच्छति। तदुक्तं स्थाणुद्वारा यूपसंस्कारार्थः। अन्यः दृष्टान्तः दीयते कथं? देवदत्तधारितायाः शुचिदेशनिधानम् इव देवदत्तसंस्कारार्थम्। देवदत्तधारितायाः सृजः सृजः नाम माला। देवदत्तः किं करोति? मालां धरति। देवदत्तः महान् पुरुषः इति स्वीक्रियते। तेन माला धृता अस्ति। अनन्तरं तेन माला कुत्र स्थाप्यते? अनन्तरं सः एकत्र स्थापयति।
अनन्तरम् यदा शुचित्वं सम्पादयति खलु, तदा सा कुत्र स्थापयति? देवदत्तेन धृता माला अस्ति, अतः स्थाने स्थापनीया इति शुचिदेशे स्थापयति खलु। किमर्थं? देवदत्तः महान् पुरुषः आसीत्, तेन इयं माला दत्ता अस्ति, मया इतस्ततः न निक्षेप्तव्यम्, अतः समीचीनस्थाने माला स्थापनीया इति उक्त्वा इति मनसि निधाय किं करोति? युक्तप्रदेशे स्थापयति खलु। देवदत्तधारितायाः द्विजः शुचिदेशनिधानं, शुचिदेश नाम समीचीने देशे, मलिनदेशे नास्ति, च निधानं स्थापनम् इव देवदत्तसंस्कारार्थं। तद्दृष्ट्वा देवदत्तः किं चिन्तयति? मदीयः संस्कारः, वस्तुतः मालायाः संस्कारो नास्ति। तद् यदा देवदत्तः पश्यति, सः किं चिन्तयति? मया धृता माला अस्ति, तेन सम्यक् समीचीनस्थाने स्थापिता अस्ति, तर्हि तेन ममैव संस्कारः खलु, ममैव उत्कर्षो अस्ति इति सः चिन्तयति खलु। देवदत्तसंस्कारार्थं न तु स्थाण्वाहुतिः आराधोपकारिका इति उक्तं दशमे। दशमाध्याये किम् उक्तं? स्थाण्वाहुतिः आराधोपकारिका नास्ति, अपि तु सन्निपत्योपकारकम्। किमर्थं सन्निपत्योपकारकम्? आराधोपकारकस्य अपेक्षया सन्निपत्योपकारकं प्रबलं खलु, अतः सन्निपत्योपकारकम् इति स्वीकृतम्। एतावत्पर्यन्तम् आराधोपकारकस्य लक्षणं न उक्तं खलु, केवलम् आराधोपकारकम् इति केवलं टैटल् दत्तं, नाम दर्शितं खलु। सन्निपत्योपकारकस्य लक्षणम् उक्तं। किं लक्षणम् उक्तं? कर्मांग द्रव्यादि उद्दिश्य केवलं द्रव्यादि उद्दिश्य विधीयमानं कर्म, कर्मांग द्रव्यादि उद्देशेन विधीयमानं कर्म सन्निपत्योपकारकम् इति लक्षणं दत्तम्। इदानीम् आराधोपकारकस्य लक्षणं दीयते। द्रव्यादि अनुद्दिश्य केवलं विधीयमानं कर्म इति खलु। नाम किं कर्तव्यं? पूर्वं किं कृतं? द्रव्यादि उद्दिश्य किञ्चित् कार्यं कृतम्। इदानीं तु द्रव्यादि उद्दिश्य किञ्चित् कार्यं न क्रियते, तूष्णीं क्रियते, केवलं विधीयमानं, नाम यं कमपि उद्दिश्य न क्रियते। पूर्वं तु द्रव्यमुद्दिश्य देवतामुद्दिश्य प्रोक्षणम् अवहननम् इत्यादिकं कृतं खलु। इदानीं तु तादृशं किमपि न क्रियते, द्रव्यमुद्दिश्य वा देवतामुद्दिश्य वा किमपि न क्रियते, केवलं तूष्णीं क्रियते। यथा प्रयाजति, समिधो यजति इति वाक्येन विहितं, व्रीहिं प्रोक्षति इति वचनं विहितं, व्रीहिं प्रति द्रव्यं प्रति प्रोक्षणं करोति इति इत्येवं रूपेण न विहितं, केवलं प्रयाजः यष्टव्यः इत्युक्तं खलु। द्रव्यादि अनुद्दिश्य केवलं विधीयमानं कर्म आराधोपकारकम्। एतत् किं करोति? आरात्, दूरात्, दूरात् उपकरोति खलु। यागस्वरूपस्य अपेक्षया दूरात् उपकरोति, दूरे स्थित्वा उपकारं जनयति। सन्निपत्योपकारकं तु यागस्वरूपं प्रत्येव उपकारं जनयति, संनिपत्य उपकरोति खलु। यथा प्रयाजादिः, उदाहरणं दीयते, प्रयाजादिः, प्रयाजाः कति सन्ति? 5। तदेवं निरूपितं द्विविधम् अपि अङ्गजातम्। अङ्गजातं नाम अङ्गजातम्, अङ्गजातं नाम अङ्गं समाप्तम् इति वा, जातं समाप्तम्, अङ्गसमूहः पूर्वमागतम्, अद्य प्रातःकाले एव आगतम्। एवम् अङ्गजातं द्विविधं भवति, अङ्गसमूहः द्विविधः। अङ्गानाम् अपूर्वार्थत्वम् इति अन्तिमः विषयः। अनन्तरम् अन्यः विधिः भवति, विनियोगविधौ अन्तिमः विषयः भवति अङ्गानाम् अपूर्वार्थत्वम्। अङ्गानाम् अपूर्वार्थत्वं नाम किम्? अपूर्वं प्रति अङ्गं कारणं भवति, अङ्गद्वारा अपूर्वस्य उत्पत्तिर्भवति इति ज्ञायते। कीदृशम् अपूर्वम्? इदानीं द्रष्टव्यम्। तच्च न यागादिस्वरूप प्रयुक्तं स्वरूपे अनर्थक्यात् तदतिरिक्तापि तत्सिद्धेः। तत्र कः अर्थः?
शर्करां विनापि मधुरता भवति चेत् खलु शर्करायाः अपेक्षा भवति वा? हुँ? लेखनीं विना लिखितुं शक्यते चेत् लेखनी अपेक्षिता भवति वा? नास्ति। एवं यागादीनां स्वरूपं यदस्ति देवतोद्देशेन द्रव्यत्यागः इति तं प्रति अपेक्षा नास्ति खलु तच्च न तच्च अङ्गं न यागादिस्वरूपप्रयुक्तं यागस्वरूपेण प्रयुक्तं नास्ति यागस्वरूपं प्रयोजकं नास्ति एवम् अङ्गं प्रयोज्यं नास्ति अनुष्ठेयं नास्ति खलु यागादिस्वरूपम् अनुष्ठापकं नास्ति अङ्गम् अनुष्ठेयं नास्ति स्वरूपे अनर्थक्यात् यागस्वरूपं प्रति अङ्गमस्ति इति स्वीकुर्मश्चेत् वैयर्थ्यं भवति व्यर्थता भवति किमर्थं यागस्य स्वरूपं तद्विनापि भवति अतः किं स्वीकर्तव्यं तदन्तरेणापि तत्सिद्धेः तदन्तरेण नाम अङ्गं विनापि अङ्गमन्तरेण अपि तत्सिद्धेः यागस्वरूपसिद्धेः यदि शर्करां विनापि माधुर्यं भवति तर्हि किं स्वीकर्तव्यं शर्करायाः अपेक्षा नास्ति तद्विनापि भवति किन्तु अपूर्वप्रयुक्तं किं स्वीकर्तव्यम् अपूर्वप्रयुक्तम् अपूर्वार्थम् अपूर्वं प्रयोजकम् अस्ति अपूर्वं किं करोति अनुष्ठापयति मम उत्पत्त्यर्थं भवतः अनुष्ठानं भवतु तव अनुष्ठानं भवतु इति खलु अपूर्वप्रयुक्तमेव व्रीहि न वहन्ति अपूर्वं भवति वा न भवति परन्तु नियमापूर्वम् इति किञ्चित् भवति खलु किमर्थं विहितत् मुखेनैव अस्माभिः तुषविमोकः सम्पादितः इत्यतः किञ्चित् अपूर्वम् अतिरिक्तं भवति यद्यपि दृष्टं फलं परन्तु नियमापूर्वम् इति किञ्चित् किमर्थं यः नियमः विहितः सः नियमः अस्माभिः पालितः खलु अतः तादृशनियम पुरस्सरम् एकम् अपूर्वं भवति नियमापूर्वम् तच्च यागादि स्वरूप न यागादि स्वरूप प्रयुक्तम् स्वरूपे अनर्थक्यात् तदन्तरेणापि तत्सिद्धेः किन्तु अपूर्व प्रयुक्तमेव न हि तदन्तरेण अपूर्वं भवति इत्यत्र किञ्चित् प्रमाणमस्ति तदन्तरेण अङ्गमन्तरेण अपूर्वं भवति वा प्रोक्षणं न कृतम् अपूर्वं भवति वा अवहननं न कृतम् अपूर्वं भवति वा अवहननं न कृतं दृष्टं फलम् अस्ति इत्यतः अस्माभिः किं कृतम् एतत् नखावितरणं कृतम् अथवा यन्त्रागारे दत्तं खलु दृष्टफलं तु प्राप्तं परन्तु अपूर्वप्राप्तिर्न भवति अपूर्वं प्राप्यते तर्हि किं कर्तव्यम् अपूर्वस्य प्राप्त्यर्थं यः विहितः तस्यैव अनुष्ठानं कर्तव्यं विहितस्य पालनं कर्तव्यम् अनुष्ठानं कर्तव्यं न तदन्तरेण अपूर्वं भवति तदन्तरेण नाम विहितमङ्गम् अन्तरेण अन्तरेण नाम विना अपूर्वं भवति अपूर्वं न अपूर्वमस्ति न भवति अपूर्वस्य उत्पत्तिर्न भवति खलु तदन्तरेण अपूर्वं भवति इत्यत्र न किञ्चित् प्रमाणमस्ति अत्र नकारस्य नियः अत्र अन्वयः न प्रमाणमस्ति तदन्तरेण अङ्गमन्तरेण अपूर्वम् उत्पद्यते इत्यत्र किञ्चित् प्रमाणं न अस्ति न अस्ति नास्ति किमपि प्रमाणं नास्ति अतः अपूर्वस्य सम्पादनार्थम् अस्माभिः अङ्गानाम् अनुष्ठानं कार्यं तस्य अदृष्टत्वात् खलु अदृष्टमेव अदृष्टम् उत्पद्यते विहितरीत्या अनुष्ठानं न च एवं प्राधान्यात् अदृष्टत्वाच्च फलप्रयुक्तमेव किं न स्यात् इति वाच्यम् एतत् किमस्ति समाधानं वा प्रश्नः न च वाच्यम् इत्यस्ति अतः प्रश्नः कः प्रश्नः अस्माभिः उक्तम् अपूर्वप्रयुक्तत्वम् इत्युक्तं खलु अपूर्वं प्रयोजकमस्ति इत्युक्तम् अपूर्वं प्रयोजकम् इति किमर्थं स्वीक्रियते फलमेव प्रयोजकम् इति वदतु खलु किमर्थम् अस्माकं किम् अपेक्षते अपूर्वम् अपेक्षते वा फलम् अपेक्षते वा फलम् अपेक्षितमस्ति खलु अतः फलमेव प्रयोजकम् इति भवतु किमर्थम् अपूर्वं प्रयोजकम् इति किमर्थं वदति इति प्रश्नः न च एवं प्राधान्यात् प्राधान्यं कस्य फलस्य खलु अदृष्टत्वात् अदृष्टं किम् एतदपूर्वं खलु अदृष्टत्वाच्च
फलप्रयुक्तम् एव किन्न स्यात् फलं प्रयुक्तम् इति किमर्थं न स्वीक्रियते इति वाच्यं न च वाच्यं अपूर्वं पूर्वम् उत्पद्यते फलस्य अपेक्षया खलु फलं तु कदापि यदा कदापि उत्पद्यते अतः अपूर्वमेव सन्निकर्षात् अपूर्वमेव प्रयोजकम् इति स्वीक्रियते किमर्थं फलभावनायां फलभावना का दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यादि वाक्यविहिता भावना फलभावना तादृश फलभावनायां यागस्यैव करणत्वात् करणं किं समानपदश्रुत्या धात्वर्थः यागः करणं खलु करणत्वात् अङ्गानां च करणानुग्राहकत्वात् पूर्वं स्वामिने इत्यत्र बहुधा आगतम् अङ्गं नाम किम् इत्युक्ते करणानुग्राहकं करणं नाम साधनं यागं प्रति साधनं यागं करणं प्रति किं करोति अनुग्रहं करोति उपकारं जनयति अनुग्राहकत्वात् तदर्थत्वे बुद्धे तदर्थत्वं नाम अङ्गानां यागार्थत्वं यागं प्रति उपकरोति यागार्थत्वे बुद्धे ज्ञाते तत्र च आनर्थक्यप्रसक्तौ तत्र नाम कुत्र यागं प्रति अङ्गम् अङ्गं विनापि यागं किं यागस्य सिद्धिर्भवति खलु आनर्थक्यप्रसक्तौ यदा वैयर्थ्यं यागस्वरूपं प्रति अङ्गं कारणम् इति वदामश्चेत् वैयर्थ्यम् आनर्थक्यप्रसक्तौ तेन स्वापूर्वमेव उपस्थाप्यते यागजन्यम् अपूर्वमेव उपस्थाप्यते नाम स्वरूपार्थं नास्ति अपि तु यागजन्य अपूर्वार्थम् अङ्गानाम् अनुष्ठाने उपस्थाप्यते किमर्थं सन्निकर्षः फलापेक्षया अपूर्वं सन्निकृष्टं फलं तु विप्रकृष्टं पूर्वं यः न्यायः दर्शितः सः न्यायः पुनः प्रदर्श्यते किं दीक्षणीयादिशब्देन एकत्र पूर्वं दीक्षणीयशब्देन किं कृतं केवलं दीक्षणीया इत्यस्ति तथापि किं कियत्पर्यन्तम् अस्माभिः धावितं दीक्षणीया पूर्वं प्रति धावितं दीक्षणीया पूर्वं साध्यम् इति उक्तं ह्यः शब्देन तदपूर्वं न तु फलम् उपस्थाप्यते विप्रकर्षः यागजन्यं यत् फलमस्ति तदेव साध्यम् इति नोक्तं दीक्षणीया पूर्वं साध्यम् इत्युक्ते किमर्थं फलं विप्रकृष्टम् अपूर्वं सन्निकृष्टं खलु अपूर्वेपि किं कृतं फलपर्यन्तमपि नास्ति प्रधानापूर्वं वा प्रयोजकम् अथवा दीक्षणीयापूर्वं वा प्रयोजकम् इति पृष्टं खलु इदानीं फलपर्यन्तं गतम् इतोपि अग्रे गतम् दीक्षणीयापूर्वं प्रधानापूर्वम् अनन्तरं तदग्रे किमस्ति फलं खलु तृतीयस्थाने अस्ति तर्हि इतोपि दूरे अस्ति अतः तत्प्रयुक्तत्वम् अङ्गानाम् अतः न तत्प्रयुक्तत्वम् अङ्गानां तर्हि तत् न यागस्वरूपं फलविषये चलति यागस्वरूपं पूर्वमुक्तम् अनन्तरं फलं फलं न तत्प्रयुक्तत्वम् अङ्गानां तर्हि यागस्य स्वरूपं न प्रयोजयति इत्युक्तम् इदानीं किं प्रयोजकं नास्ति फलं खलु कर्मजन्यं यत् फलमस्ति प्रधानजन्यं यत् फलमस्ति तद् प्रयोजकं नास्ति इति उक्तम् अतः एव अगन्म इति मन्त्रः विकृतौ ऊहितव्यः इति उक्तं नवमे नवमे नाम नववादने वा नवमे अध्याये फलदेवतयोश्च इत्यत्र फलदेवतयोश्च इति सूत्रम् तस्मिन् अधिकरणे एतत् सूत्रघटिते घटिते अधिकरणे एतदुक्तं किमुक्तम् अत एव नाम अतः एव अतः तस्मात् कारणात् अतः एव तस्मात् कारणात् नाम कस्मात् कारणात् पूर्वं कृतं फलं प्रयोजकं नास्ति इति उक्तम् अङ्गं प्रति फलं न प्रयोजकम् इति खलु तस्मात् कारणात् यस्मात् कारणात् फलं प्रति फलं
प्रयोजकम् अंगं प्रति नास्ति तस्मात् कारणात् अकस्मात् इति मन्त्रः विकृतौ ऊहितव्यः इति उक्तम्। किमर्थं फलप्रयोजकं नास्ति इत्यतः प्रकृतौ कः मन्त्रः अस्ति? अगन्म स्व स्वरगन्म इति मन्त्रः अस्ति। स्व स्वः नाम स्वर्गः खलु। प्रकृतौ दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यत्र स्वर्गः फलं, स्वर्गः प्रकाशनीयः खलु। स्वर्गरूपफलं प्रकाशनीयं खलु। अतः स्वर्गविषये किमस्ति? मन्त्रः अस्ति। मन्त्रः स्वर्गं प्रकाशयति। तस्य किं विकृतौ किम् अस्ति? फलं न, स्वर्गः रूपफलं न भवति। प्रकृतौ स्वर्गः फलं। किमर्थं? दर्शपूर्णः स्वर्गकामो यजेत इत्युक्तं। स्वर्गकामः, स्वर्गकामः नाम स्वर्गफलं। स्वर्गफलं प्रकृतौ। विकृतौ किमस्ति? शौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः। शौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः। ब्रह्मवर्चसफलं। तर्हि किं कर्तव्यम्? अकर्म ब्रह्मवर्चसम् इति वक्तव्यं खलु। किमर्थं? विकृतौ फलम् भिन्नं, प्रकृतौ फलं भिन्नं खलु। यथा देवताप्रकाशन मन्त्रस्य ऊहः क्रियते विकृतौ। अग्ने जुष्टं निरूपयामि इति मन्त्रस्य ऊहं कृत्वा सूर्याय जुष्टं निरूपयामि इति विपरिणामः क्रियते, परिवर्तनं क्रियते। तद्वदेव अत्रापि ऊहः कर्तव्यः। अगन्म स्वः इति यः मन्त्रः अस्ति अगन्म ब्रह्मवर्चसम् इति वक्तव्यं। किमर्थं? विकृतौ ब्रह्मवर्चसफलम् इति मन्त्रः विकृतौ ऊहितव्यः, विकृतौ ऊहनीयः खलु। नाम मन्त्रस्य परिवर्तनं इति उक्तं नवमे। फलप्रयुक्तत्वे तु यदि फलं प्रयोजकं भवति चेत् किं भवति तर्हि? फलं प्रयोजकं चेत् किं भवति? शौर्यादि विकृतिषु स्वर्गरूपफलाभावात् मन्त्रः न प्रवर्तते नतरां च ऊहितव्यः स्यात्। फलप्रयोजकं चेत् किं भवति? स्वर्गरूपफलं कुत्र अस्ति? केवलं प्रकृतौ अस्ति। विकृतौ स्वर्गरूपफलं नास्ति। यदि स्वर्गरूपफलं प्रयोजकं तर्हि अयं मन्त्रः केवलं प्रकृतौ एव भवति, विकृतौ न भवति खलु। किमर्थं? प्रयोजकं फलं, स्वर्गरूपं फलं। किं स्वः इति पदमस्ति खलु, स्वरव्ययं स्वर्गनाक खलु। तर्हि स्वर्गरूपफलं प्रयोजकं, स्वर्गरूपफलप्रयोजकं चेत् तत् प्रकृतौ एव अस्ति, विकृतौ नास्ति खलु। विकृतौ ब्रह्मवर्चस्फलं। तर्हि मन्त्रस्य प्राप्तिरेव न भवति, अतिदेशो न भवति। किमर्थं? विकृतौ फलं स्वर्गः नास्ति इत्यतः। प्रयोजकमेव नास्ति। प्रयोजकः नास्ति चेत् अतिदेशो न भवति। तदेव उक्तं फलप्रयुक्तत्वे तु शौर्यादि विकृतिषु स्वर्गरूपफलाभावात् मन्त्रः न प्रवर्तेत। मन्त्रस्य प्रवृत्तिः न स्यात्। नतरां च ऊहितव्यः, ऊहोऽपि न भवति स्म इति। तत्सिद्धम् अङ्गानाम् अन्यप्रयुक्तत्वम्, अन्यप्रयुक्तत्व अनुपपत्तेः अपूर्वप्रयुक्तत्वम्। अन्यप्रयुक्तत्वं नाम फलप्रयुक्तत्वम्। अन्यशब्देन फलं स्वीकर्तव्यम्। अङ्गानां फलप्रयुक्तत्व अनुपपत्तेः, अनुपपत्तिः नाम न उपपद्यते, न संभवति इत्यतः अपूर्वप्रयुक्तत्वम्। अपूर्वप्रयुक्तत्वं नाम अपूर्वं प्रयोजयति, अपूर्वं प्रयोजकम्। अङ्गम् अङ्गं किम्? एकं प्रयोजकं चेत् अपरम्, एकम् अङ्गं चेत् अपरम् अङ्गी खलु। एकं प्रयोजकं चेत् तद्भिन्नं प्रयोज्यं। प्रयोज्य प्रयोजकभावः न श्रुतो वा? तत्रापि सन्निपत्योपकारकाणां द्रव्यदेवतादि संस्कारद्वारा यागरूपे उपयोगात् उत्पत्तिपूर्वार्थत्वम्। तर्हि सन्निपत्योपकारकं कं प्रति कस्य उत्पादकम्? उत्पत्तिपूर्वार्थत्वम्। उत्पत्तिपूर्वं प्रति अङ्गम्। अपूर्वस्य कति प्रकाराः सन्ति? पूर्वं श्रुतं वा? अपूर्वस्य कति प्रकाराः? अङ्गापूर्वं
यागेषु कति भेदाः सन्ति? अङ्गमस्ति, प्रधानमस्ति, प्रधानसमूहः अस्ति, अनन्तरं फलं जनयति खलु। एवं चत्वारः अंशाः सन्ति। तर्हि अङ्गजन्यम् अपूर्वम्, अङ्गापूर्वम्, अङ्गापूर्वम् एकम्, अनन्तरं यागः, प्रधानयागः, प्रधानयागजन्यम् अपूर्वम्, उत्पत्त्यपूर्वं द्वितीयम्, अनन्तरं दर्शपूर्णमासयोः समूहद्वयमस्ति। समूहद्वये एकत्र यागत्रयम्, अपरत्र यागत्रयमस्ति खलु। तर्हि यागत्रयं मिलित्वा एकमपूर्वं भवति। यागत्रयजन्यम् अपूर्वत्रयं मिलित्वा एकमपूर्वं भवति। समुदायापूर्वम् इति एकं जातम्। अङ्गापूर्वम्, उत्पत्त्यपूर्वं, समुदायापूर्वम्, अनन्तरम् अतिरिक्तमस्ति सर्वं मिलित्वा, एतत् त्रयमपि मिलित्वा अन्तिमम् एकमपूर्वं भवति। प्रधानापूर्वं, परमापूर्वं, फलापूर्वम् इति न। फलं जनयति, एतदेव प्रधानं सर्वापेक्षया। अतः प्रधानापूर्वं, फलापूर्वम् एवं अङ्गपूर्वं नास्ति, एतत् अन्तिमं। प्रधानापूर्वं, फलापूर्वं खलु। एवं च तर्हि अपूर्वाणि कति? चत्वारि। किम्? अङ्गापूर्वम्, उत्पत्त्यपूर्वं, समुदायापूर्वम्, अनन्तरं फलापूर्वम्। इदानीम् अङ्गं कुत्र उपयुज्यते इति ज्ञातव्यं खलु। कीदृशम् अपूर्वं प्रति सहकरोति इत्युक्ते तत्रापि सन्निपत्योपकारकाणां द्रव्यदेवतादिसंस्कारद्वारा। सन्निपत्योपकारकं कस्य संस्कारकं? द्रव्यं संस्करोति, व्रीहिं प्रोक्षति इत्यत्र, व्रीहिन् अवहन्ति इत्यत्र, एवं देवतां संस्करोति पशुपुरोडाशयागः इत्यत्र। द्रव्यदेवतादि संस्कारद्वारा यागस्वरूपे उपयोगात्। यागस्य स्वरूपं, स्वरूपं नाम केवल स्वरूपं न स्वीकर्तव्यम्, अपूर्वपर्यन्तं धावनीयम् इति उक्तम्। यागस्वरूपे उपयोगात् उत्पत्त्यपूर्वार्थत्वम्, उत्पत्त्यपूर्वं प्रति एतद् कारणं भवति। अतः एव औषधधर्म अवघातादीनाम् आद्येन प्रवृत्तिः तेषाम् आग्नेय अपूर्व प्रयुक्तत्वात्। दर्शपूर्णमासयोः कति यागाः सन्ति? षड् यागाः सन्ति। ते के? आग्नेययागः, अनन्तरं ऐन्द्रं दधि, ऐन्द्रं पयः, एतत् मास्तु, दर्शे मास्तु, पूर्णिमायाम्। अग्नियागः, उपवंशयागः, अग्निशोमीय पुरोडाशयागः। आग्नेययागे द्रव्यं किम्? यदाग्नेयो अष्टाकपालो, किं द्रव्यं? पुरोडाशः। आग्नेययागे पुरोडाशः द्रव्यं खलु। अनन्तरं द्वितीयः यागः भवति उपवंशयागः। तत्र द्रव्यं किम्? आज्यं। तत्र द्रव्यम् आज्यं। तर्हि किं सन्ति? आज्यं प्रति केचन धर्माः सन्ति, पुरोडाशं प्रति केचन धर्माः सन्ति खलु। कदाचित् किं भवति? इतस्ततः स्यात्। आज्यधर्माणाम् अनुष्ठानं पुरोडाशेषु स्यात्, पुरोडाशधर्माणाम् अनुष्ठानम् आज्येषु स्यात्। तन्न भवति। किमर्थं न भवति? औषधधर्म अवघातादीनाम्। औषधं नाम किम्? मेडिसिन्, औषधम्। औषधं नाम औषधः फलपक्वान्ताः इति शास्त्रम्। पक्वतापर्यन्तं यत् सस्यं तिष्ठति तत् सस्यं किं? सस्यं औषधं। किम? व्रीहि, गेहूं, चावल, ये सब क्या है? कब तक रहता है? वो फलपक्व माने जब चावल मिलता है बाद में भी रहता है क्या? चावल देने के बाद भी रहता है, गेहूं देने के बाद भी रहता है क्या? कब तक रहता है? चावल मिलने तक रहता है, चावल देके मर जाता है कि नहीं? है कि नहीं? है। तो ये सब क्या है? औषधि। तदेव उक्तम् औषधधर्म अवघातादीनां तादृश औषधस्य, औषधं नाम व्रीह्यादिकं, व्रीहिम् उद्दिश्य धर्म, अङ्गम्,
किमङ्गं क्रियते? प्रोक्षणं क्रियते। व्रीहिं प्रोक्षति। प्रोक्षणम् अवघातादीनाम् अवघातादिकम् अवहननं व्रीहिन् अवहन्ति। अवहननादीनाम् आज्ये प्रवृत्तिर्नास्ति। आज्यं नाम घृतं। घृतं प्रति प्रयोगः न क्रियते। घृतं प्रति कुट्टनं क्रियते वा? प्रोक्षणं क्रियते वा? पानी डाल देंगे? नहीं। न प्रवृत्तिः तेषाम् आग्नेय अपूर्व प्रयुक्तत्वात्। तेषां केषां? व्रीह्यादीनं वा? औषधधर्माणाम् अङ्गानां नाम प्रोक्षणम् अवहननम् इत्यादिकं यदङ्गमस्ति तत् किं प्रयुक्तम्? आग्नेय अपूर्व प्रयुक्तम्। प्रयुक्तत्वात् इत्यस्ति षष्ठ्वम् अस्ति तेषां षष्ठी प्रयुक्तं त्वम् अस्ति तद् निष्कासनीयं परिवर्तनीयं। किं कर्तव्यं? तेषां तत् तत् आग्नेय अपूर्व प्रयुक्तम्। आग्नेय अपूर्वेण प्रयुक्तम् एवं तत् नाम अङ्गं। तत् अङ्गम् आग्नेयापूर्व प्रयुक्तम्। अङ्गं प्रयोज्यम् आग्नेयापूर्वं प्रयोजकम्। आग्नेयापूर्वम् औषधधर्मस्य प्रयोजकम् इत्यतः आज्यं प्रति न गच्छति। आज्यधर्मस्य प्रयोजकं किम्? उपांशु यागीय अपूर्वम्। आज्यधर्मस्य प्रयोजकम् उपांशु याजापूर्वम् खलु। पुरुडाशधर्माणां प्रयोजकं किम्? आग्नेयापूर्वम्। आज्यस्य च तदर्थत्वाभावात् इत्युक्तं तृतीये। तृतीये नाम तृतीयाध्याये। तृतीयाध्याये मीमांसायां कः विषयः? अंगांगीभावविषयः। अंगांगीभावनिरूपणावसरे एतदुक्तम्। आज्यस्य तदर्थत्वाभावात्। आज्यस्य आग्नेयापूर्वार्थत्वं नास्ति। आग्नेयापूर्वं प्रति आज्यं नास्ति। अवगतं वा? आरादुपकारकाणां तु स्वरूपे अनुपयोगात् परमापूर्वार्थत्वं। सन्निपत्योपकारकविषयः समाप्तः। आरादुपकारकं कं प्रति उपकरोति इति विचारः चलति। आरादुपकारकाणां तु स्वरूपे अनुपयोगाः यागस्वरूपे अनुपयोगात् परमापूर्वार्थत्वं। परमापूर्वं प्रति उपकारं जनयति। अन्तिमम् अपूर्वं परमापूर्वं फलापूर्वम्। आरादुपकारकं नाम प्रयाजः। प्रयाजः कं प्रति उपकारं करोति? फलजनकं यद् अपूर्वमस्ति तं प्रति उपकारं जनयति। तत्र उत्पत्तिपूर्वस्य यागस्वरूप अनुष्ठानानन्तरम् एव उत्पद्यमानत्वात् सन्निपत्योपकारकाणां पूर्वाङ्गाणां तदुत्पत्तौ उपयोगः। किमस्ति? उत्पत्तिपूर्वस्य। उत्पत्तिपूर्वं कदा उत्पद्यते? यागेन उत्पद्यते खलु। प्रधानयागस्य अनुष्ठानं यदा समाप्यते तदनन्तरमेव उत्पत्तिपूर्वस्य उत्पत्तिः। उत्पत्तिपूर्वस्य यागस्वरूप अनुष्ठान अनन्तरमेव यागस्य अनुष्ठानं यदा समाप्यते तदनन्तरमेव उत्पत्तिपूर्वम् उत्पद्यते। एव उत्पद्यमानत्वात् सन्निपत्योपकारकाणां। सन्निपत्योपकारकं नाम प्रोक्षणम् इत्यादि तत्सर्वं किं करोति? पूर्वाङ्गाणां प्रधानयागस्यापेक्षया पूर्वमपि केचन कानिचन अङ्गानि सन्ति। प्रधानयागस्य समनन्तरमपि कानिचन अङ्गानि सन्ति खलु। पूर्वं किमुक्तं? समुग्धाकारेण उक्तं। सन्निपत्योपकारकं सर्वं किं करोति इत्युक्तम्। इदानीं प्रधानयागस्यापेक्षया पूर्वं विद्यमानं सन्निपत्योपकारकं कं प्रति उपकरोति इत्युक्ते तदुत्पत्तौ उपयोगः। उत्पत्तिपूर्वस्य उत्पत्तौ उपयोगः। उत्पत्तिपूर्वम् उत्पादयति। उत्तराङ्गाणाम् उत्तराङ्गं नाम उत्तराङ्गं प्रधानयागस्य समनन्तरं विद्यमानम् अङ्गं किं करोति? तेषां तत् स्थितौ उपयोगः। तस्य स्थितौ नाम कस्य स्थितौ? उत्पत्तिपूर्वस्य स्थितौ खलु। पूर्वतनम् अङ्गं किं करोति? उत्पत्तिपूर्वस्य उत्पत्तौ साकारं करोति। अनन्तरम् उत्पत्तिपूर्वम् उत्पन्नं प्रधानयागः अनुष्ठितः। उत्पत्तिपूर्वम् उत्पन्नम् उत्पन्नानन्तरम् उत्पत्तिर्भवति वा? न भवति खलु। एकं पेन् निर्मितं, लेखनी निर्मिता अस्ति, पुनः निर्माणं भवति वा? निर्माणानन्तरं न निर्माणं भवति खलु। एवम् उत्पत्तिपूर्वं सिद्धं जातम्,
अनन्तरं तस्य निर्माणं नास्ति, तर्हि किं कर्तव्यम्? उत्तराङ्गानां तु तेषां नाम उत्पत्त्यपूर्वाणां तेषाम् अङ्गानाम् तत् स्थितौ, तस्य स्थितौ, तस्य नाम उत्पत्त्यपूर्वस्य स्थितौ अवस्थितौ उपयोगः एवं उत्पत्त्यपूर्वं रक्षति खलु। नाम फलजननयोग्यतां सम्पादयति खलु। एकवारम् उत्पन्नं नाम तद् न नश्यति। नश्यति वा? नमस्कारं कुर्मः देवं प्रति। अपूर्वम् उत्पन्नम् अनन्तरं नष्टं भवति वा? नास्ति, अपूर्वं भवति, परन्तु फलजननयोग्यतां कदाचित् न सम्पादयति। तदर्थं फलजननयोग्यता सम्पादनार्थम् अस्माभिः किं कर्तव्यं? यागस्य समनन्तरं विद्यमानानाम् अङ्गानाम् अनुष्ठानं कर्तव्यम्। परमापूर्वस्य तु साङ्गप्रयोग अनुष्ठानानन्तरमेव उत्पद्यमान सर्वेषाम् आराधुपकारकाणां तदुत्पत्तौ प्रयोग बहिर्भूतस्य च तत् स्थितौ उपयोगः। आराधुपकारकस्य विषये इदानीं विचारः। आराधुपकारकं कीदृशं भवति? प्रधानयागस्य अपेक्षया पूर्वमपि भवति, अनन्तरमपि भवति। यथा सन्निपत्योपकारः प्रधानयागस्य पूर्वमासीत्, अनन्तरमपि आसीत्। एवम् आराधुपकारः प्रयाजः पूर्वं, अनुयाजः प्रधानयागस्य समानन्तरं भवति, अनन्तरं भवति, अनन्तरं खलु। परमापूर्वस्य तु साङ्गप्रयोग अनुष्ठानानन्तरमेव उत्पद्यमानत्वात्। साङ्गं नाम अङ्गेन सहितं साङ्गं नाम अङ्गसहितं यत् प्रधानमस्ति तस्य अनुष्ठानसमनन्तरमेव परमापूर्वम् उत्पद्यमानत्वात् सर्वेषाम् आराधुपकारकाणां, सर्वेषां नाम पूर्वतनानाम् आराधुपकारकाणां तद् अग्रे विद्यमानानाम् आराधुपकारकाणां च तत् स्थितौ तदुत्पत्तौ नाम तस्य उत्पत्तौ, तस्य कस्य आराधुपकारकस्य उत्पत्तौ उपयोगः। प्रयोग बहिर्भूतस्य तु तत् स्थितौ उपयोगः। प्रयोग बहिर्भूतं, प्रयोगो नाम अनुष्ठानं, यागस्य अनुष्ठानम् उच्यते प्रयोगः। प्रयोगस्य अपेक्षया बहिः अपि कानिचन अङ्गानि भवन्ति। कुत्र? अग्रे प्रदर्श्यते। तत् स्थितौ उपयोगः क्रियते। यथा बृहस्पतिसवस्य वाजपेयेन इष्ट्वा बृहस्पतिसवेन यजेत इति वाजपेयोत्तरकालम् अङ्गत्वेन विहितस्य वाजपेयापूर्वस्थितौ उपयोगः। दृश्यताम्। केवलं प्रकरणे एव अङ्गानि न भवन्ति। यागसम्बद्धमेव अङ्गं भवति इति नास्ति, तद्भिन्नमपि भवति, प्रयोगबहिर्भूतमपि भवति। केवलम् एकस्मिन् यागस्य यः प्रयोगः भवति तत् प्रयोगसम्बद्धमेव अङ्गं साक्षात् इति नास्ति। गतं बृहस्पतिसवः इति एकः यागः वाजपेयेन इष्ट्वा बृहस्पतिसवेन यजेत इति वाक्यमस्ति। वाजपेयेन इष्ट्वा, वाजपेययागः कः? अटल बिहारी वाजपेयी। वाजपेयी नाम कः? ज्योतिष्ठोम विशेषः। ज्योतिष्ठोमस्य सोमयागस्य सप्त संस्थाः सन्ति, तत्र कश्चन यागः भवति वाजपेयः। वाजपेयम् इष्ट्वा नाम कः अर्थः ज्ञायते? भुक्त्वा नाम भोजनं समाप्य इत्यर्थः। इष्ट्वा नाम इष्टिं समाप्य खलु, यागं समाप्य। वाजपेयेन इष्ट्वा बृहस्पतिसवेन यजेत, बृहस्पतिसवयागः कर्तव्यः। तर्हि वाजपेययागं समाप्य बृहस्पतिसवस्य अनुष्ठानं कर्तव्यम् इति उक्तम्। तेन किं ज्ञातम्? एकं समाप्तं, तदनन्तरं किञ्चित् अनुष्ठीयते इति ज्ञायते। क्त्वा प्रत्ययस्य विद्यमानत्वम् इति वाजपेय उत्तरकालं वाजपेयस्य समनन्तरम् अङ्गत्वेन विहितस्य वाजपेयः किम्? अङ्गी, तदङ्गं भवति बृहस्पतिसवः। बृहस्पतिसवस्य किमस्ति? अङ्गत्वेन विहितस्य वाजपेय अपूर्वस्थितौ उपयोगः। वाजपेयः प्रधानयागस्य समनन्तरं तद् पूर्वम् उत्पद्यते, अनन्तरं क्रियते बृहस्पतिसवः, तेनापि अपूर्वम् उत्पद्यते। तद् अपूर्वं किं करोति? प्रधानयागस्य अपूर्वम् उत्पन्नं खलु, एतत् किं करोति इत्युक्ते तं रक्षति। वाजपेयापूर्वस्य स्थितौ उपयोगः। स्थितौ नाम तस्य रक्षां करोति। रक्षां करोति नाम
फलेन सामर्थ्यं जनयति। उपयोगः तस्य प्रागेव उत्पन्नत्वात्। तस्य प्रागेव उत्पन्नत्वात् नाम तस्य कस्य बृहस्पतिसभापूर्वस्य प्रागेव उत्पन्नत्वात्। बृहस्पतिसवस्य नास्ति, वाजपेयस्य खलु, तस्य वाजपेयस्य प्रागेव उत्पन्नत्वात्। वाजपेयी अपूर्वं यदस्ति तत् पूर्वमेव उत्पन्नम् इत्यतः इत्युक्तं चतुर्थे। अतः बृहस्पतिसवस्य पूर्वम् अनन्तरम् उपकरोति, वाजपेयस्य पूर्वं पूर्वमेव उत्पन्नम् इति चतुर्थे। चतुर्थे नाम चतुर्थे अध्याये तत्सिद्धं सर्वदा अङ्गानाम् अपूर्वार्थत्वम्। एवञ्च अङ्गं किं भवति? अपूर्वप्रयुक्तमेव भवति खलु। अपूर्वं सर्वदा प्रयोजकम्, अङ्गं प्रयोज्यम्। अङ्गानाम् अपूर्वप्रयुक्तत्वं प्रकृतमनुसरामः। तर्हि बहु अधिकम् उक्तं खलु। अतः किं वदति? प्रकृतमनुसरामः। प्रकृतं नाम विचारं चिन्तयामः। विधिविचारः आसीत् आदौ। उत्पत्तिविधिः, विनियोगविधिः खलु। विधेः चातुर्विध्यम् इत्यादिकम् उक्तम्। उत्पत्तिविधिः, विनियोगविधिः, अधिकारविधिः, प्रयोगविधिः। प्रकृतम् अनुसरामः तदेवं निरूपितः संक्षेपतः प्रयोगविधिः खलु। सर्वदा उक्तं, संक्षेपेणैव बहु उक्तं खलु। अतः अर्थसङ्ग्रहस्य पठनं मास्तु, मम ग्रन्थस्यैव पठनं भवतु। बहु संक्षेपेण मया निरूपितमस्ति खलु। न्यायप्रकाशस्य अध्ययनं कुर्वन्तु इति संक्षेपशब्दः दत्तः खलु। संक्षेपतः विनियोगविधिः, अनन्तरं किं? प्रयोगविधिः। श्वः आरभ्य प्रयोगविधिः भविता खलु। इदानीम् आचार्याः प्रायः किमपि किञ्चित् वदन्ति। अनन्तरं यदि समयः भवति तर्हि श्वस्तनविषये किञ्चित् पीपीटी अस्ति, तदनन्तरं प्रदर्शयामि। श्रीराममहोदयस्य कृते धन्यवादाः व्याख्रियन्ते अस्माभिः। एतावता त्रीणि दिनानि एतैः विशिष्य प्रकरणम् अधिगत्य तत्रापि उमेशभट्टैः यावत् पाठितं तदनन्तरं बहु आसीत्। तत्सर्वं यदा शिशुभिरपि अवगन्तुं शक्यते एवं चित्रप्रदर्शनेन प्रदर्शनेन च सम्यक् यतैः उपपादितं। एतत् सर्वम् अस्माकं सन्तोषाय भवति। एतेषाम् आचार्याणाम् अस्माभिः धन्यवादाः प्रणामाः समर्प्यन्ते। तदतिरिच्य अस्माभिः किमपि दातुं नैव शक्यते। अन्यदपि केचित् शृङ्गगिरितः आगतवन्तः, एवं बेङ्गळूरुतः, चेन्नैतः, एवम् एते तु वाराणसीतः आगतवन्तः। एतेषां मातृसंस्था भवति अस्माकं विश्वविद्यालयः। अतः एतेषाम् अत्र आगमने अति उत्साहो भवति। अतः तदपि सन्तोषाय अस्माकं यावत् दिनत्रयम् अत्र उषितं यतैः परमसन्तुष्टान्तरङ्गाः इमे तद् साक्षात् दृष्टं। नाम अत्र विद्यमानाः सर्वे अपि अन्तरङ्गमित्राण्येव। अतः तेषां सविधे प्रीतिरपि दर्शनेन भवति एतेषाम्। अतः सन्तोषः, एतेभ्यः धन्यवादाः व्याख्रियन्ते। अधुना अस्याः कक्ष्यायाः आध्यक्ष्यं वोढुं रङ्गनाथन् महाभागान् प्रार्थितवन्तः वयं। ह्यः एव तैः अत्र आगन्तव्यमासीत्, परन्तु साहित्यविभागे साक्षात्कारः तदा आसीत्। पदे पदे मत्कृते एते मेसेज् पोस्ट् कृतवन्तः, मया आगन्तव्यम् इति। तदनन्तरं 7:30 सार्धसप्तवादनानन्तरमेव एते गृहं गतवन्तः। अतः अद्यापि विरामः स्वीकृतः, तथापि मया प्रार्थिताः अवश्यं विरामः अस्ति चेदपि विश्वविद्यालयः नागन्तव्यः इति नियमो नास्ति खलु। अतः भवद्भिः अवश्यम् आगन्तव्यम् इति। अत्र उपस्थितिः अस्ति चेदपि विरामो नास्ति चेदपि बहिर्गम्यते खलु। एवं विरामः अस्ति चेत् तत्र आगन्तुं शक्यते खलु इति पृष्टवान्। अवश्यम् आगमिष्यामि इति उक्तवन्तः। सायङ्कालेपि एतैः पोस्ट् कृतं 6 वादने आगमिष्यामि इति।
समयपरिपालनं, समये तिष्ठ सुग्रीव इत्युच्यते खलु। एवं सुग्रीवमहाराज आज्ञा इव यतैः आगतम्। एतानधुना अनुरुन्धे द्वित्राणि वाक्यानि श्रोतृभ्यः उपदेष्टव्यानि इति कृपया। श्रीवेङ्कटाद्रिलयः कमलाकामुकपुङ्गम् अपूर्वविभूतिर्नस्तरङ्गेतुमङ्गलम् श्रीशैलवंशश्रितपारिजात श्रीवासतातारेकैकपात्रं तत्त्वंशरं पण्डितराजमार्यं श्रीशैलतातं गुरुमाश्रयामः। सर्वेभ्यः नमांसि। अस्माकं विश्वविद्यालयस्य मीमांसा विभागेन इदं प्रथमतया पञ्चदशदिनात्मिका एका राष्ट्रीया कार्यशाला आयोजिता। तदर्थम् अहं तेषां कृते विशेषरूपेण धन्यवादं व्याहरामि। किमर्थं नाम एवं रूपेण यदि कार्यशाला आयोज्यते चेदेव बहवः छात्राः अत्र आगत्य तत् शास्त्रज्ञानं प्राप्तुं शक्नुवन्ति। अस्माभिः अपि चिन्त्यते एवं रूपेण, किन्तु कदा सेत्स्यति इति न ज्ञायते। तदपि मीमांसान्यायप्रकाशस्य आदिमभागस्य पङ्क्त्यध्ययनमिति समीचीनम् एकं शीर्षकं दत्तवन्तः। अनुस्यूते प्रायः दशमदिनाङ्कात् इयं कार्यशाला अविच्छिन्नरूपेण गच्छन्ती अस्ति। मम भ्रातृकल्पाः आचार्याः नारायणन् महोदयाः एव महता श्रमेण अमुं कार्यक्रमं निर्वहन्तः सन्ति। एकं विषयं वदामि। मीमांसा विभागे अद्वितीयाः भवन्ति, शास्त्रेपि अद्वितीयाः भवन्ति TSR नारायणन् महोदयः। तत्र अतिथ्यध्यापकरूपेण यः आगच्छति स तु अत्यन्तं विद्वान् भवति, कार्यदक्षः अपि भवति। पूर्वम् अस्माकं श्रीराममहोदयः अतिथ्यध्यापकरूपेण आसीत्। सर्वाणि कार्याणि आचार्याणां तत्र नियमेन सः कृतवान्। अतः मीमांसा विभागः रक्षितः। ततश्च अयम् आगतः महेशभट्टः। सोऽपि एतादृशे कर्मणि कुशलः इति मया यदा एतत् सर्वं दृष्टं, नाम एकस्य साहाय्यं विना किमपि कर्तुं न शक्यते। आचार्याः TSR नारायणन् महोदयाः शास्त्रपण्डिताः भवन्ति। अन्यदेकं जानन्ति वा? अहं कम्प्यूटर् एव न जानामि। एते कन्नडभाषायां संस्कृतभाषायां च वेगेन टैप् कुर्वन्ति आचार्याः। अतः तेषां न तादृशं ज्ञानमस्ति। एवं लौकिकम् अलौकिकं ज्ञानमपि अस्ति एतेषाम् आचार्याणाम्। एकः महात्मा तिष्ठति चेत् तस्य आशीर्वादेन अस्माभिः यत्किमपि कार्यं कर्तुं शक्यते। अतः अस्माकं तत्र श्रीराममहोदयः अत्यन्तं प्रियतमः अस्ति। सर्वदापि सः हसन्मुखः एव भवति। महेशोपि एवमेव अस्ति। अतः मीमांसाविभागस्य अतिथि अध्यापकत्वेन यौ तावत् आगतवन्तौ, एकस्तु पर्मनेण्ट् प्राप्तवान्, अयमपि प्राप्स्यति इत्येव अस्माकं तत्र उद्देश्यमस्ति। भवतु नाम तत्र मया किं वक्तव्यम्? आचार्यान् अपृच्छम्, हरे किं वदामि, अहं किमपि न जानामि। विभूषणं मौनम् अपण्डितानां। तस्मिन् शास्त्रे यद्यपि मम पितामहस्य मातुलाः मीमांसा अर्णवः, मीमांसा धुरन्धराः, किन्तु अहं तावत् निरक्षरकुक्षिः अस्मि। तस्मिन् विषये मम तथा पाण्डित्यं नास्ति। तैरुक्तं भवन्तः आगच्छन्तु, आध्यक्ष्यं वहन्तु, अध्यक्षभाषणं कुर्वन्तु। केवलम् अध्यक्षभाषणं कृत्वा गम्यते चेत् सर्वत्रापि गच्छन् किमपि न भाषितमिति। अतः अहम् अन्विष्टवान्। यः श्रीराममहोदयं पृष्टवान्, तेन कानिचन चित्राणि प्रेषितानि। आचार्यान् पृष्टवान्, तैः अपि उक्तं तत्र अतिदेशः इत्यादिकमस्ति, तद्विषये भाषणं भवन्तः यदि कुर्वन्ति समीचीनं। किन्तु द्वयमपि बुद्धौ न प्रविष्टम्। अतः अहम् अन्विष्टवान्। काव्यपाठः अस्ति किल, सद्य परनिर्वृतये इत्यादिरूपेण
अस्माकं ये कवयः भवन्ति ते सर्वशास्त्रज्ञाः इति सर्वैः ज्ञातव्यम्। किमर्थं जानन्ति वा? साहित्यशास्त्रं ये पठन्ति किमपि तत् शास्त्रमेव नास्ति इति सर्वेषाम् अभिप्रायः। अन्यानि शास्त्राण्येव शास्त्राणि, साहित्यं तु न शास्त्रमिति वदन्ति। किन्तु राजशेखरः वदति अयं तावत् पञ्चमी साहित्यविद्येति यायावरीयः इति वदति। पञ्चमी साहित्यविद्या एवम् उपकारकत्वात् सप्तममङ्गं साहित्यमिति राजशेखरस्य वचनमस्ति। किमर्थं वदामि नाम, ये कवयः भवन्ति ते शास्त्रज्ञाः न भवन्ति, ये शास्त्रज्ञाः भवन्ति ते कवयः न भवन्ति इति एका अपप्रथा सर्वत्रापि विद्यते। किन्तु अस्माकं ये कवयः भवन्ति ते सर्वशास्त्रज्ञाः। सर्वेषु शास्त्रेषु तेषां महती गतिरस्ति इति प्रतिपादयितुमेव अहमत्र आगतः। जानन्त्येव, किन्तु अथापि किञ्चित् वक्तव्यं किल। नैषधीयचरितं, नैषधं विद्वदौषधमिति महती प्रथा विद्यते। तत्र दमयन्ती स्वयंवरवर्णनं महते मनोहराय कल्पते। नाम दमयन्ती स्वयंवरार्थं, नाम नलदमयन्ति किल, दमयन्ती स्वयंवरार्थं सर्वेपि आगच्छन्ति। साक्षात् आदिशेषः अपि आगन्तुम् इष्टवान्। किमर्थम् आगन्तुम् इष्टवान् नाम, तस्याः सौन्दर्यं तथा अस्ति, सोऽपि स्वयंवरार्थम् आगन्तुम् इष्टवान्। तस्मिन् समये किं जातं जानन्ति वा? अरे, अहं स्वयंवरार्थं गच्छामि, इन्चार्ज् दातव्यं किल। अद्य तावत् विभागाध्यक्षः नास्मि इति बलिचक्रवर्ती महोदय जानाति। अहं तु अद्य नास्मि, दिनत्रयं यावत् अहं न, अतः इन्चार्ज् कुत्रापि दातव्यं किल। तर्हि आदिशेषः, अरे भवान् आगच्छतु, अरे वयं सर्वेपि भवान् अत्रैव तिष्ठतु इत्युक्तौ। अतः आदिशेषः गन्तुं न अपारयत् दमयन्ती स्वयंवरार्थं। पुनः पितामहः चतुर्मुखब्रह्मा सोऽपि ऐच्छत् गन्तुं। सर्वे उक्तवन्तः, अरे दमयन्ती तावत् भवतः वस्तुतः किं भवति, पौत्री सदृशी भवति, भवान् गच्छति चेत् सम्यक् न भवति इति स उक्तम्। ईश्वरः परमशिवः अपि ऐच्छत्, किन्तु सः गन्तुं न पारे। किमर्थं नाम, अर्धनारी भार्या अत्रैव अस्ति, अन्यत्र स्वयंवरार्थं सः कथं गन्तुं शक्नोति। अतः अर्धन् भार्या अस्माकं पार्श्वे भवति चेत् अन्यां स्त्रियं द्रष्टुं शक्नुमो वा? न शक्नुमः। अतः अर्धनारीश्वरत्वात् ईश्वरस्य मनसि आसीत् भावना, दमयन्ती स्वयंवरार्थं गन्तव्यमिति, किन्तु सोऽपि न अगच्छत्। अन्ये इन्द्रादयः सर्वेपि गतवन्तः। गत्वा तत्र बहु सम्यक् वर्णयन्। किमर्थं वदामि नाम, एतत् सर्वं भवतु नाम कवेः कल्पनाचातुर्यं सर्वं। तत्र नैषधे पञ्चमसर्गे तावत् एकः श्लोकः, प्रायः 19चत्वारिंशत्तमः श्लोकः, विश्वरूपकलनादुपपन्नं तस्य जैमिनि मुनित्वमुदीये, विग्रहं मकभुजामसहिष्णुः व्यर्थतां मदशिनं सनिनाय। विश्वरूपकलनात् उपपन्नं तस्य जैमिनिमुनित्वमुदीये इति जैमिनिमुनेः स्मरणम् अकरोत् अयं श्रीहर्षः। किमर्थं जैमिनिमुनेः तत्र स्मरणं किमर्थं करणीयं? जैमिनिमुनित्वं सः प्राप्तवान्। किं जातं जानन्ति वा? नारदं, नाम दमयन्ती स्वयंवरः चलन्नस्ति, इन्द्रादयः गताः, पुनः आगताः। नारदमुद्दिश्य वदति, हे नारद, एवं तत्र एतादृशरूपेण मम अनुभवः आगतः अस्ति। किमर्थं नाम, विश्वरूपकरणात् इत्यनेन किं भवति, मम सोदरः भवति उपेन्द्रः, तत्र अस्ति उपेन्द्रस्य प्रस्तावः अस्ति। सः विश्वरूपकलनं कृतवान्। यथा जैमिनिः विश्वरूपकलनम् अकरोत्, तद्वत् अयमपि अकरोत् इति सामान्य तत्र अर्थः। तत्र किं भवति, युद्धभीतिः इन्द्रस्य नास्ति। किमर्थं नाम, देवान् सर्वानपि उपेन्द्रः साक्षात् श्रीमन्नारायणः
देवान् सर्वान् अपि रक्षत्। नाम असुरान् उद्दिश्य यदा देवाः गच्छन्ति युद्धकरणार्थं तदानीं भगवान् देवतानां सर्वासाम् अपि तत्र नाम साहाय्यं विना वा तेषां कृते अवकाशम् अदत्वा अयमेव सर्वं तत्र सर्वानपि संहरति। तदानीम् अयं वदति इन्द्रः मम यः तावत् वज्रायुधविशेषः अस्ति तस्य प्रयोजनं नास्ति इति वदति। पश्यन्तु अत्र उपेन्द्रस्य जैमिनिमुनित्वं लब्धम्। उपेन्द्रः जैमिनिमुनिः अभूत् इति वदति। कथं भोः इति चेत् विश्वरूपकरणम् अनेन कृतं। नाम सर्वाणि युद्धानि भगवता कृतानि। एवमेव मत्स्य कूर्मादि अवताराः भगवता श्रीमन्नारायणेन स्वीकृताः। स्वीकृत्य सर्वेषामपि तत्र राक्षसानां हननम् अकरोत् इत्यस्ति। तत्र राक्षसेन सह देवतानां यः विरोधः अस्ति तं विरोधं भगवान् न सहति। नाम स्वयमेव गत्वा सः सर्वानपि हन्ति भगवान्। तस्मिन् समये मदनिशं नाम मम आशने अग्निपातः वज्रायुधविशेषः अस्ति किल तस्य वज्रायुधस्य व्यर्थतां सम्पादितवान् इति वदति। अत्र पश्यन्तु जैमिनिः अपि एवं रूपेण अकरोत् इति वदन्ति। किमर्थं नाम विश्वरूपशब्दस्य एकत्र सूत्रमिति एकः अर्थः अस्ति। एवञ्च अयं जैमिनिः अपि 12 लक्षणीं प्रणिनाय इति 12 अध्याय उपेतम् एकं शास्त्रं तावत् रचितवान् इति कृत्वा विश्वरूपकलनं भगवान् यथा अकरोत् जैमिनिः अपि एवमेव अकरोत्। जैमिनिमुनित्वम् उदीये। एवञ्च विश्वरूपकलनमिति यः शब्दः अस्ति तत्र उभयत्रापि समानरूपेण विद्यते। अनन्तरं किं जानन्ति वा जैमिनिः देवतानां तावत् नाम शरीरमस्ति इति नाङ्गीकरोति किल शरीरं शरीरं देवतानां विद्यते मन्त्रमयी देवता किल पठन्नोक्तवान् किन्तु तत्र अस्य अभिप्रायः कवेः अभिप्रायः जैमिनिः तावत् देवतानां शरीरमस्ति इति नाङ्गीकृतं मन्त्रमयी देवता इत्येव मन्त्रः वा भवतु हविर्वा भवतु शब्दमयी देवता मन्त्रः तदेव सः अङ्गीकरोति। अत्रापि किं भवति देवतानां तावत् विग्रह असहनं करोति। अधुना वज्रहस्तः पुरन्दरः इति वाक्यमस्ति। अत्रापि जैमिनिमते तत्र वज्रहस्तः सः उपेन्द्रः नाम सः पुरन्दरः भवति इत्यत्रापि तत्र सम्मतिः नास्ति। एतत् सर्वमपि एते सर्वेपि अर्थवादाः इत्येव जैमिनिमते प्रशंसा यद्भवति तत्सर्वम् अर्थवादवाक्यानि भवन्ति। अतः स्वार्थे तावत् तात्पर्यं विना केवलं देवतानां देवतानां प्रशंसा वाक्यानि इमानि इत्येव वदति। एवञ्च अशनेः व्यर्थता कल्पनमिति यद् भवति तत्रापि उभयसाधारणमस्ति। एवं रूपेण पूर्वमीमांसा सिद्धान्तस्य यः प्रवर्तकः जैमिनिः तस्य तावत् स्मरणम् अनेन कविना कृतमस्ति। द्वितीयः विषयः माघः तत्र शिशुपालवधे 11 सर्गे 41तमे श्लोके कथं तत्र नाम अग्निहोत्रविषयः कथं भवति सान्नायं नाम कीदृशं भवति इति वदति। प्रतिशरणमशीर्न ज्योतिरग्न्याहितानाम् अग्नि आहितानां विधिविहितविधिज्ञैः सामिधेनीरधीत्य कृतगुरुदुरितागध्वंसमध्वर्युवर्यैः हुतमयमुपलीढे साधु सान्नायमग्निः इति माघे तावत् तत्र विशेषरूपेण अयं तावत् वदति माघः नाम प्रत्येकस्मिन् गृहे अग्निहोत्रादिकं चलत् भवति सर्वत्रापि चलति। तत्र शास्त्रोक्तेन सम्पूर्णमहं वक्तुं न जानामि च नाम
चत्वारः स्वराः भवन्ति। चतुर्भिः स्वरैः कदाचित् तत्र होमादिकं क्रियते इत्यादिकमस्ति। नाम तादृशमन्त्राः तत्र तादृशान् मन्त्रान् पठन्ति। यदा तादृशाः मन्त्राः पठ्यन्ते तस्मिन् समये समस्तानि पापानि सर्वाणि अपि गच्छन्ति इत्येवं रूपेण अस्ति। नाम अध्वर्युश्रेष्ठाः सान्नाय अग्नि प्रज्वलनं यदा भवति तस्मिन् समये एतान् मन्त्रान् पठन्ति इत्युक्त्वा नाम अग्निप्रज्वलनार्थं यः मन्त्रः पठ्यते नाम स च मन्त्रः किं भवति न व्रतो वा सामीचीनि मन्त्राः भवन्ति तस्य तावत् आरम्भं न जानामि व्रतो व्रजा इत्यादिकमस्ति याज्ञापूर्वम वाक्यमन्त्राः अपि भवन्ति ऐन्द्रं दध्यम् अमावास्यायाम् ऐन्द्रं पयः अमावास्यायाम् इत्येवं रूपेण दधिपयसि तत्र विधीयते। एवम् अस्मिन् काव्ये यदा चन्द्र अस्तमय वर्णनं करोति तदानीम् एकस्य कालस्य तावत् नाम निर्देशं करोति। नाम चन्द्रास्तमनं भवति सूर्योदयः अपि भवति किल सूर्योदयः भवति। तस्मिन् समये माघकविः सान्नाय शब्दः यः भवति तस्य तावत् हविर्मात्रपरतया सः केवलं हविर्मात्रपरतया प्रयोगं कृतवान्। यथा अपाय्य सान्नाय्य निकाय्य धाय्यमान हविर्निवास सामिथेनेषु इति सूत्रं यत् भवति तत्र सान्नाय शब्दस्य तावत् माघः हविर्मात्रपरतया प्रयोगं कृतवान्। एवं चन्द्रास्तमय वर्णनपूर्वकं सूर्योदयस्य वर्णनं कुर्वन् कदाचित् नाम किं भवति कृष्णपाड्यमी भवति किल तस्मिन् समये तावत् अस्य प्रयोगः न सम्भवति इत्यादिकं तत्र वर्णयति। एवञ्च एतादृशरूपेण ऋत्विजः ये भवन्ति ते सर्वेपि एतादृश अग्निहोत्रादि कर्म कुर्वन्ति इत्येवं रूपेण केवलं स्थालीपुलाकन्यायेन नाम मम मनसि या भावना अस्ति अहं यावत् जानामि तावदेव अत्र उक्तवान्। एवं कवीनां यानि काव्यानि भवन्ति तेषां काव्यानां सम्यक् पठनेन सर्वेषां शास्त्राणां महान् परिचयः भवति। केवलं सद्यः परनिर्वर्तिः इति नास्ति शास्त्रपाण्डित्यमपि काव्येभ्यः प्राप्तुं शक्यते इति उक्त्वा एतादृशम् अवकाशं दत्तवद्भ्यः आचार्येभ्यः मदीयान् धन्यवादान् व्याहृत्य अस्माकं प्रियतमः श्रीरामः यद्यपि विद्यते काश्याम् अथापि तस्य मनः अत्रैव भवति। दिनत्रयं यावत् अत्रैव उषितवान् सः महोदयः नाम इतोपि अवकाशः भवति चेदपि स्थातुं शक्नोति। तथा अस्माकं विश्वविद्यालयस्य विषये नाम इदमेव तस्य तावत् सकलविध किं भवति उत्पत्तिस्थानं नाम इतः एव अयं महोदयः मीमांसाशास्त्रप्रवेशिनी इति एकम् अद्भुतं ग्रन्थं रचितवान्। तस्य ग्रन्थस्य पठनेन अस्माभिः सम्यक् मीमांसाशास्त्रे के विषयाः सन्ति इति अस्माभिः ज्ञातुं शक्यन्ते। नाम किञ्चित् ज्ञायते चेत् अधिकं तावत् शास्त्रप्रवेशं कृत्वा अस्माभिः प्राप्तुं शक्यते। तादृशः महोदयः अत्र दिनत्रयं यावत् अत्र स्थित्वा सम्यक् पाठितवान्। अहमपि तदा तदा किञ्चित् क्लिक् कृत्वा पश्यामि एतादृशरूपेण अस्ति। एवं महेशभट्टः इति आचार्याणां तत्र विशेष अनुग्रहः सर्वेषां भवतु। एते महान्तः भवन्ति ज्ञान अनुष्ठानसम्पन्नाः भवन्ति। केवलं दर्शनमात्रेण अहं तावत् किञ्चित् पटाटोपं प्रदर्शयामि ते तथा न प्रदर्शयन्ति। येषां तावत् सम्यक् शास्त्रपाण्डित्यं भवति ते कदापि तत्र स्वकीयं ज्ञानं न येषां मादृशाः ये भवन्ति ते एवं रूपेण भवन्ति। यतः एतादृश अवकाशं दत्तवद्भ्यः भवद्भ्यः सर्वेभ्यः अपि मदीयं धन्यवादं व्याहृत्य विरमामि। नमस्कारः। धन्यवादाः। इदानीं सामान्यतः चक्रवर्ती रङ्गनाथन् महाभागान् भवन्तः किं जानन्ति? अत्र अध्यापकाः इत्येव जानन्ति, एवं न एते न्यायशास्त्रम् अधीतवन्तः। एवम् अस्मद् गुरुचरणानां NSR दादाचार्यमहाभागानां सविधे
अत्यन्तप्रियतमाः मे तेषां शिष्यत्वेन वयं सर्वेपि शिष्याः एव तथापि अत्यन्तप्रियतमाः एतेषां क्रमे सम्यक् सन्ति तेषां सविधे एव भोजनादिकं सर्वमपि यतः बहिः नैव स्वीकुर्वन्ति तादृशाः तेषां सविधे वेदान्तसम्प्रदाय सर्वानपि विषयानपि एते अधीतवन्तः एवं टीवी पापुलारिटी अस्ति एतेषाम् अत्र एस्विबिसि श्री वेङ्कटेश्वर भक्तिचेरन् देवनाथाचार्याः अस्मत् गुरुचरणाः वदन्ति नारायण अहं वा त्वं वा गच्छामश्चेत् कोऽपि न पश्यति रङ्गनाथः आगच्छति चेत् तमेव पश्यन्ति सर्वे तमेव नमस्कुर्वन्ति इति यतः नाम तादृशप्रभावः अस्ति परिहासार्थं न उक्तं सत्यम् उक्तं तैः तादृशाः अद्यापि सर्वानपि ग्रहीतुं शक्यते एतान्तु तेषां ग्रहणं नैव भवति कुतः इति चेत् प्रातः 7:00 उपन्यासः भवति गोदादेव्याः पासुरगाथाः सन्ति तद्विषये उपन्यासः तदनन्तरं गृहे आराधनं कदाचित् पाकः अनन्तरं भुक्त्वा अत्र आगन्तव्यम् अत्र तु 4 विभागाः एतैः निर्वाह्यन्ते तादृशानि कार्याणि सन्ति अतः बहु मया फोन् क्रियते चेदपि नैव अटेण्ड् कुर्वन्ति यतः सर्वदा मीटिङ्ग् भवति इति वदन्ति अथवा कक्षायां सन्ति एतादृशाः एतत् स्तुतिनिन्दान निन्दास्तुतिरेव स्तुतिनिन्दान निन्दास्तुतिरेव यतः एते अस्मत् प्रार्थनाम् अङ्गीकृत्य अत्र समागताः इति कृत्वा महते सन्तोषाय अन्यच्च एतैः मीमांसा परिभाषायाः डी ताताचार्यैः व्याख्यानपुरस्सरं यत् पूर्वं मुद्रितं सः ग्रन्थः एतैः प्रकाशितः एवम् अर्थसङ्ग्रहस्यापि डी ताताचार्यैः एतैः उक्तं स्वपितामहस्य मातुलाः इति ते मीमांसार्णवाः ते तादृशाः डी ताताचार्याः अर्थसङ्ग्रहस्य व्याख्यानं लिखितवन्तः तद् व्याख्यानसहितम् अर्थसङ्ग्रहम् एते प्रकाशितवन्तः एवं 2016 मध्ये अस्माभिः 12 अध्यायविषये संगोष्ठी आयोजिता तदानीमपि एते अत्र आगताः आद्यक्षं वोढ्वा अस्मान् अनुगृहीतवन्तः एतादृशेभ्यः धन्यवादान् व्याकुर्मः अनन्तरम् अस्माकं श्रीरामस्य विषये यते उक्तं मीमांसाशास्त्रप्रवेशिनी इति न केवलं मीमांसाशास्त्रप्रवेशिनी परन्तु विशिष्टाद्वैत वेदान्तप्रवेशिनी अपि अनन्तरम् अद्वैतवेदान्तेपि सर्वत्रापि मुरलीधरशर्ममहाभागाः यथा आसन् ते एव स्वयम् आहूय यतैः लिख्यते तेषां सविधे प्रदर्श्यते तेन एतत् पर्याप्तं न भवति इतोपि विवरणं देयम् इतोपि पट्टिका सर्वं देयं भवति इति कृत्वा नाम उत्साहयन्ति उपद्रवमपि कृतवन्तः तदापि एतैः सम्यक् सर्वं प्रकाशितं तादृशाः भागवताः अस्माभिः अधुना यत्किञ्चित् सम्मानं समर्प्यते अधुना चक्रवर्ती रङ्गनाथन् महाभागः सम्प्रार्थये अस्माकं श्रीराममहाभागस्य सभाजनार्थं सह
शान्तरेण कार्यक्रमो अत्रैव समीप्सति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम्। श्वः प्रातः 8:00 यथापूर्वं सर्वैः आगन्तव्यं। श्वः के.ई. धरणीधरन् महाभागाः अस्मान् बोधयन्ति, अतः साक्षात् 8:00 आगच्छन्तु इति प्रार्थना।